ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ ನರಸಿಂಹದೇವರನ್ನು ದೇವರು ಮುನಿಗಳು ಹಾಗೂ ಇಂದ್ರದೇವರು ಕೂಡ ಪೂಜಿಸುತ್ತಾರೆ ಎಲ್ಲ ರಾಜರು ಕೂಡ ನರಸಿಂಹದೇವರನ್ನು ಪೂಜಿಸುತ್ತಿದ್ದರು ನರಸಿಂಹದೇವರು ಶ್ರೀ ನರಸಿಂಹ ರೂಪ ತೆಗೆದುಕೊಂಡಾಗ ಶಾಂತ ರೂಪದಲ್ಲಿ ಇರುತ್ತಾರೆ ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀಲಕ್ಷ್ಮೀ ನರಸಿಂಹ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ ಈ ಮಂತ್ರದ ಹೆಸರು ಶ್ರೀ ನೃಸಿಂಹ ಧ್ಯಾನ ಮಂತ್ರ ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧೆ ಹಾಗೂ ಭಕ್ತಿಯಿಂದ ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಯಾವುದೇ ಸಂದೇಹವಿಲ್ಲದೆ ಸುಖ ಪ್ರಾಪ್ತಿಯಾಗುತ್ತದೆ ಮತ್ತು ದುಷ್ಟಶಕ್ತಿಗಳ ಬಾಧೆ ದೂರವಾಗುತ್ತದೆ ಈ ಫಲಗಳ ಜೊತೆಗೆ ಧನಲಾಭವಾಗುತ್ತದೆ ಹಾಗೂ ಮಾಡುವ ಎಲ್ಲ ಕೆಲಸದಲ್ಲಿ ಗೆಲುವು ದೊರೆಯುತ್ತದೆ ಇಂದಿನ ಮನೆ ಮದ್ದು ಹೀಗಿದೆ ನಿಮಗೆ ಪಿತ್ತದೋಷದಿಂದ ತೊಂದರೆಯಾಗುತ್ತಿದ್ದರೆ ಈ ಮನೆಮದ್ದನ್ನು ಉಪಯೋಗಿಸಿ ಒಂದು ಮುಷ್ಟಿ ಹಸಿಕಡಲೆಯನ್ನು ರಾತ್ರಿಯ ಸಮಯದಲ್ಲಿ ಎರಡು ಲೋಟ ನೀರಿನಲ್ಲಿ ನೆನೆಸಿ ಇಡಿ ಬೆಳಿಗ್ಗೆ ನೀರಿನಿಂದ ಹಸಿಕಡಲೆಯನ್ನು ತೆಗೆಯಿರಿ ನಂತರ ಈ ನೀರಿಗೆ ಸ್ವಲ್ಪ ಕಲ್ಲು ಸಕ್ಕರೆ ಹಾಗೂ ಜೀರಿಗೆ ಪುಡಿಯನ್ನು ಸೇರಿಸಿ ಸೇವಿಸಿ ಹೀಗೆ ಕೆಲವು ದಿನ ಮಾಡಿದರೆ ಪಿತ್ತದೋಷದಿಂದ ಉತ್ಪತ್ತಿಯಾದ ಸಮಸ್ಯೆ ಹತೋಟಿಗೆ ಬರುತ್ತದೆ ಬಂಧುಗಳೇ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಒತ್ತಿ ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಶ್ರೀ ಶ್ರೀಲಕ್ಷ್ಮೀನರಸಿಂಹಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्दृसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं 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 ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्द्रसिंहं विभुं ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः वन्दे देवमुनीन्द्रवन्दितपदं लक्ष्मीन्दृसिंहं विभुम् ॐ श्रीलक्ष्मीन्द्रसिंहाय नमः